ॐ अथ श्रीगणेशमङ्गलाष्टकं स्तोत्रम्। ॐ गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इव वक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय ज्येष्ठदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रात्क्षिप्तामृतघटाय च सुरवृन्दानिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्धाविलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। ॐ श्रीगणेशमङ्गलाष्टकं स्तोत्रं सम्पूर्णम्। ॐ गङ्गणपतये नमः।